తెలంగాణ సంస్కృతి సాంప్రదాయాలకు ప్రతీకగా నిలిచే లష్కర్ జాతర షురు అయింది బోనాల మహోత్సవాల్లో భాగంగా సికింద్రాబాద్ ఉజ్జయిని మహంకాళి అమ్మవారి ఆలయం సర్వాంగ సుందరంగా ముస్తాబైంది బోనాలు తొట్టెలు పలహారం బండ్ల ఊరేగింపు ప్రారంభమైంది ఇక రేపు రంగం పోతురాజుల గావు అంబారిపై అమ్మవారి ఊరేగింపు ఉండడంతో ఉత్సవ కమిటీ అధికార యంత్రాంగం అన్ని ఏర్పాట్లు పూర్తి చేసింది ॐ भूर्भुवस्वः अग्न आयों शिपवस आसो अर्जमिषञ्चनः आरे पादस्वदुच्छुना स्वाहाग्नये पवमानाय इदं न मम ऋषि पवमान पांचजन्य पुरोहित तमी महे महादय इदमग्नए पवमानय इदम न मम ओं भूर्भुव अग्ने पवस्व अस्मे वर्चस्वीर दद्रय मई भोष इदमग्नए पवमानय इदम न मम ओं

ॐ अग्ने वरुणस्य विद्वान् देवस्य हेलोपयासिाः यदि स्वामह्नितमशोषिचानो विश्वा तेषांसि प्रममोऽभ्यस्मत् इदमग्निवर्णाभ्यामिदम् न मम ॐ सद्वन्नो अग्निभमो भव अस्या उषसो विष्टौ अवयश्वनो वरुणम् नराणोणे तम् सुभवो नेधे इदमग्निवरुणाभ्यामिदम् नम ओम् इमम् मे वरुणश्रुने हवमध्या च मृणय त्वामवस्वराजदे इदम् वरुणाय इदम् न मम ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अहे न मानो वरुणे अबोध्यरुषम् समानहाभ्यमोषे इदं मरुणाय इदं न मम ॐ ये देशदम् मरुणये विद्यया भाषा विददा महान्तः भीर्णाद्य सवितोद विष्णुर्विश्वे दे मुञ्चन्तु मरुदा स्वर्गाः इदम् मरुणाय विश्वेभ्यो देवेभ्यो मरुभ्यः सर्गेभ्यः निजम् न मम ओमयाश्चाग्स्य न विशस्य पाश्च सत्यमित्वमयासि अयानो य